चिद्रूपा काञ्चीपुरसेम्निकामपीठगता काचन विहरति करुणा काश्मीरस्तबककोमलाङ्गलता कञ्चन काञ्चीतिलकं करधृतकोदण्डबाणशृणिपाशं कठिनस्तनभरनम्रं कैवल्यानन्दकन्दमवलम्बे चिन्तितफलपरिपोषण चिन्तामणिरेव काञ्चिनिलया मे चिरतरसुचरितसुलभा चित्तं शिशिरयतु चित्सुधाधारा कुटिलकचं कठिनकुचं कुन्दस्मितकान्तिकुङ्कुमच्छायं कुरुते विहृतिं काञ्च्यां कुलपर्वतसार्वभौमसर्वस्वं पञ्चशरशास्त्रबोधन परमाचार्येण दृष्टिपातेन काञ्चीसीम्निकुमारी काचन मोहयति कामजेतारम् परया काञ्चीपुरया पर्वतपर्याय पीनकुचभरया परतन्त्रा वयमनया पङ्कजसब्रह्मचारिलोचनया ऐश्वर्यमिन्दुमौलेः ऐकात्म्यप्रकृतिकाञ्चिमध्यगतम् ऐन्दवकिशोरशेखरम् ऐदम्पर्यं च कास्ति निगमानां श्रितकम्पासीमानं शिथिलितपरमशिवधैर्यमहिमानं कलये पाटलिमानं कञ्चन कञ्चुकितभुवनभूमानम् आदृतकाञ्चीनिलयम् आद्याम् आरूढयौवनाटोपाम् आगमवतंसकलिकाम् आनन्दाद्वैतकन्दलीं वन्दे तुङ्गाभिरामकुचभर शृङ्गारितमाश्रयामि काञ्चिगतं गङ्गाधरपरतन्त्रं शृङ्गाराद्वैततन्त्रसिद्धान्तम् काञ्चितमणिकाञ्चन काञ्चीम् अधिकाञ्चि काञ्चिदद्राक्षम् अवनतजनानुकम्पाम् अनुकम्पाकूलम् अस्मदनुकूलाम् परिचितकम्पातीरम् पर्वतराजस्य सुकृतसन्नाहम् परगुरुकृपया वीक्षे परमशिवोत्सङ्गमङ्गलाभरणम् दग्धमदनस्य शम्भोः प्रधीयसीं ब्रह्मचर्यवैदग्धीं तव देवि तरुणिमश्री चतुरिमपाको न चक्षमे मातः मदजलतमालपत्रा वसनितपत्रा करधृतखनित्रा विहरति पुलिन्दयोषा भुञ्जाभूषा फणीन्द्रकृतवेष अङ्केषुकिनी गीते कौतुकिनी परिसरे च गायकिनी जयसि सविदेम्ब भैरविमण्डलिनी
स्रवसि शङ्खकुण्डलिनी प्रणतजनतापवर्गा कृतरणसर्गा ससिंहसंसर्गा कामाक्षि मुदितभर्गा हतरिपुवर्गा त्वमेव सा दुर्गा श्रवणचलद्वेदण्डा समरोद्दण्डा धृतासुरशिखण्डा देवी कलितान्त्रषण्डा धृतनरमुण्डा त्वमेव चामुण्डा उर्वीधरेन्द्रकन्ये दर्वीभरितेन भक्तपूरेण गुर्वीमकिञ्चनार्तिं खर्वीकुरुषे त्वमेव कामाक्षी ताडितरिपुपरिपीडन भयहरण निपुणहलमुसला क्रोडपतिभीषणमुखी क्रीडसि जगति त्वमेव कामाक्षी रक्षोऽस्मि कामपीठीलालिकया घनकृपाम्बुकालिकया श्रुतियुवति कुन्तली मणिमालिकया तुहिनशैलबालिकया लीये पुरहरजाये माये तव तरुणपल्लवच्छाये चरणे चन्द्राभरणे काञ्चीशरणे नतार्तिसंहरणे मूर्तिमतिमुक्तिबीजे मूर्ध्निस्तबकितचकोरसाम्राज्ये मोदितकम्पाकूले मुहुर्मुहुर्मनसि मुमुदिशास्माकम् वेदमयीं नादमयीं बिन्दुमयीं परपदोद्यदिन्दुमयीं मन्त्रमयीं तन्त्रमयीं प्रकृतिमयीं नौमि विश्वविकृतिमयीं पुरमथनपुण्यकोटि पुञ्जितकविलोकसूक्तिरसधाटी मनसि मम कामकोटि विहरतु करुणाविपाकपरिपाटी कुटिलं चटुलं पृथुलं मृदुलं कचनयनजघनचरणेषु अवलोकितम् अवलम्बितम् अधिकं पातटममेयमस्माभिः प्रत्यन्मुख्या दृष्ट्या प्रसाददीपाङ्कुरेण कामाक्ष्याः पश्यामि निस्तुलमहो पचेलिमं कमपि परशिवोल्लासम् विद्ये विधातृविषये कात्यायनि कालिकामकोटिकले भारति भैरवि भद्रे शाकिनि शाम्भवि शिवे स्तुवे भवतीं मालिनि महेशचालिनि काञ्चीखेलिनि विपक्षकालिनि ते शूलिनि विद्रुमशालिनि सुरजनपालिनि कपालिनि नमोऽस्तु देशिक इति किं शङ्के तत्तादृक्तवनु तरुणिमोन्मेषः कामा
मन्त्रदीक्षायाम् अधिकाञ्चिकेलिलोलैः अखिलागमयन्त्रतन्त्रमन्त्रमयैः अतिशीतं मम हृदयं विषमशरद्रोहि जीवनोपायैः नन्दति मम हृदि काचन मन्दिरयन्ती निरन्तरं काञ्चीम् इन्दुरविमण्डलकुचा बिन्दुवियन्नाद परिणता तरुणी शम्पालता सवर्णं सम्पादयितुं भवज्वरचिकित्सा लिम्पामि मनसि किञ्चन कम्पातटरोहि सिद्धभैषज्यम् अनुमितकुचकाठिन्याम् अधिवक्षः पीठमङ्गजन्मरिपोः आनन्ददां भजेताम् आनङ्गब्रह्मतत्त्वबोधिसिराम् ऐक्षिशिपाशाङ्कुशधरहस्तान्तं विस्मयार्हवृत्तान्तम् अधिकाञ्चि निगमवाचां सिद्धान्तं शूलपाणिशुद्धान्तम् आहितविलासभङ्गीम् आब्रह्मस्तम्भशिल्पकल्पनया आश्रितकाञ्चीम् अतुलामाध्यां विस्फूर्तिमाद्रिये विद्याम् मूकोऽपि जटिलदुर्गतिशोकोऽपि स्मरति यक्षणं भवतीम् एको भवति स जन्तुः लोकोत्तरकीर्तिरेव कामाक्षी पञ्चदशवर्णरूपं कञ्चन काञ्चीविहारधौरेयं पञ्चशरीयं शम्भोः वञ्चनवैदग्ध्यं मूलमवलम्बे परिणतवतीं चतुर्धा पदवीं सुधियां समेत्य सौषुम्नीम् पञ्चादशवर्णकल्पितपदशिल्पां त्वां नमामि कामाक्षीम् आदिक्षन्मम गुरुराट् आदिक्षान्ताक्षरात्मिकां विद्यां स्वादिष्टचापदण्डां निदिष्टामेव कामपीठगताम् तुष्यामि हर्षितस्मरशासनया काञ्चीपुरीकृतासनया स्वासनया सकलजगद्भासनया कलितशम्बरासनया प्रेमवती कम्पायां स्थेमवती यतिमनस्सु भूमवती सामवती सत्यगिरां सोमवती शिरसि भाति हैमवती कौतुकिना कम्पायां कौसुमचापेन कीलितेनान्तः कुलदैवतेन महता कुट्मलमुद्रां धुनोतु नः प्रतिभा केनापि मिलद्देहायूना स्वाहा सहायतिलकेन सहकारमूलदेशे संविद्रूपा कुटुम्बिनी रमते कुसुमशरगर्वसम्पत् कोशगृहं भाति काञ्चिमध्यगतम्
तस्मिन् कथमपि गोपितमन्तर्मया मनोरत्नम् दग्धषडद्वारण्यं दरदलितकुसुम्बसंवृतारुण्यं कलये तव तारुण्यं कम्पातटसीम्नि किमपि कारुण्यम् अधिकाञ्चि वर्तमानाम् अतुलां करवाणि पारणामक्ष्णोः आनन्दपाकभेदाम् अरुणिमपरिणामगर्वपल्लविताम् बाणश्रुनिपाशकार्मुकपाणिमयं कमपि कामपीठगतं येणदरकोणचूडं शोणिमपरिपाकभेदमाकलये किं वा फलति ममान्यैः बिम्बाधरचुम्बिमन्दहासमुखी संबाधकरी तमसाम् अम्बा जागर्ति मनसि कामाक्षी मञ्चे सदाशिवमये परशिवमयललितपौष्पपर्यङ्के अधिक्चक्रमध्यमास्ते कामाक्षी नाम किमपि मम भाग्यम् काञ्चीरत्नविभूषां कामपि कन्दर्पसूतिकापाङ्गीं परमां कलामुपासे परशिववामाङ्कपीठिकासीनां कम्पातीरचराणां करुणाकोरकितदृष्टिपातानां केलीवनं मनो मे केषाञ्चिद्भवतु चिद्विलासानाम् आप्रतरुमूलवसतेः आदिमपुरुषस्य नयनपीयूषम् आरब्धयौवनोत्सवम् आम्नाय रहस्यमन्तरमवलम्बे अधिकाञ्चि परमयोगिभिः आदिमपरपीठसीम्नि दृश्येन अनुबद्धं मम मानसम् अरुणिम सर्वस्वसम्प्रदायेन अंकितशङ्करदेहम् अंकुरितोरोजकङ्कणाश्लेषैः अधिकाञ्चिदित्यतरुणीम् अद्राक्षं काञ्चिदद्भुतां बालां मधुरधनुषा महीधरजनुषा नन्दामि सुरभिबाणजुषा चिद्वपुषा काञ्चीपुरी केलिजुषा बन्धुजीव कान्तिमुषा मधुरस्मिते नरमते मांसलकुचभारमन्दगमनेन मध्ये काञ्ची मनो मे मनसिज साम्राज्यगर्वबीजेन धरणिमयीं पवनमयीं गगनदहनहोतृमयीं अम्बुमयीं इन्दुमयीं अम्बामनुकम्पमादिमामीक्षे लीनस्थितिमुनिहृदये ध्यानस्तिमितं तपस्यदुपकम्पं पीनस्तनभरमीडे मीनध्वजतन्त्रपरमभीष्टे